नारद उवाच प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावास स्मरे नित्यम् आयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीय कृष्णपिङ्गाक्ष गजवक्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशातानि नामानि त्रिसन्ध्या पठेन्नरः न च विघ्नभयतस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपे गणपति स्तोत्रं षड्भिर्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टोभ्यो ब्राह्मणेभ्यश्च लिखित्वा यां समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति नारदो पुराणे संकटनाशन श्रीमहागणपति स्तोत्र सम्पूर्णम्।